नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। आदि शिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपराम्। परमादरणीयानां सर्वतंत्र स्वतंत्राणां अस्मद्विद्या गुरूणां चरणारविन्दयोः साष्टांगं प्रणिपत्य पूज्यानां स्वामी चरणानां पादपद्मयोश्च सश्रद्धं प्रणम्य अद्यतनं व्याख्यानं प्रारभ्यते। ह्यस्तने व्याख्याने प्रत्ययान्त तदादि पर्युदासस्य प्रयोजनं बहुपटवः इत्यत्र अभीष्ट स्वर सिद्धिरेव वर्तते इति सिद्धान्तिना प्रतिपादितम्। तत्र कैश्चित् विद्वद्भिः पूर्वस्मिन् व्याख्याने जिज्ञासितमासीत् यत् परम गार्ग्य घटक गार्ग्य शब्दे एकार्थी भाव रूपम सामर्थ्यमेव नास्ति, तर्हि सिद्धांत पक्षेपि परम गार्ग्य घटक गार्ग्य शब्दात् कथं ययोश्च इति सूत्रेण फक् प्रत्ययः कर्तुं शक्यते। तदानीं मया उक्तं यत् तां कोटिम् अहम् अग्रे वक्ष्यामि, किन्तु ह्यः समयः अतीतः आसीत्, तस्मात् इमां कोटिम् अनुक्त्वा बहुपटवः इत्यत्र प्रत्ययान्त तदादि पर्युदासा भावे दोषम् उद्भाव्य अभीष्ट स्वर सिद्ध्यर्थं बहुपटवः इत्यत्र अभीष्ट स्वर सिद्ध्यर्थं प्रत्ययान्त तदादि पर्युदासः कर्तव्यः इति प्रतिपादितम्। किन्तु विदुषां जिज्ञासा न समाहिता, अतः अद्य वदामि। उत्तम महोदयः। अहं महोदय। भवन्तः एव पृष्टवन्तः आसन्? न महोदय। कः के
पृष्टवन्तः आसन् यत् परम गार्ग्य घटक गार्ग्य शब्दे एकार्थी भाव रूपम सामर्थ्यम नास्ति, तर्हि तस्मात् कथं फक् प्रत्ययः? सैकत महोदय, के सैकत महोदयः। ते सन्ति अत्र सैकत महोदयाः? आं महोदय। हाँ हाँ, भवन्तः वर्तन्ते? आम्। तर्हि सम्यक्। इदानीं तस्य समाधानम् उच्यते चेत् सन्तोषः। तर्हि उच्यते यत् निष्कृष्य एकार्थी भाव एव वृत्ति प्रयोजकः इति वक्तुं न शक्यते। निष्कृष्य एकार्थी भावः वृत्ति प्रयोजकः इत्यस्य कः आशयः? एकार्थी भावः कृदादिषु वृत्तिषु तिष्ठति। एकार्थी भावः एका शक्तिः वर्तते, सा च शक्तिः समुदायनिष्ठा इत्युक्ते पाचकः इत्यत्र कृत् प्रत्ययः विहितः, कृद् वृत्ति वर्तते, अतः पाककर्ता इत्यर्थ निरूपिता या एकार्थी भावात्मिका शक्ति सा पाचक शब्दे कृदन्ते अस्ति। तर्हि तस्याः एकार्थी भाव रूपायाः शक्तेः पर्याप्ति संबंधेन अधिकरणं पाचक शब्दः। तर्हि एकार्थी भाव रूपायाः शक्तेः पर्याप्ति संबंधेन यदधिकरणं तस्मादेव वृत्तिः भवति इति वक्तुं न शक्यते, अपितु पर्याप्त्या अपर्याप्त्या वा विद्यमाना एकार्थी भाव रूपा शक्तिः वृत्ति प्रयोजिका भवति इति नागेश भट्टानाम् आशयः। कथं? तर्हि प्रकृतस्थले तेन किं जातं यत् परमगार्ग्य शब्दे समासवृत्ति वर्तते। अत्र परमश्चासौ गार्ग्यश्च इति परमगार्ग्यः, अत्र विशेषणं विशेष्येन बहुलम् इति सूत्रेण समासः अस्ति। तर्हि समासवृत्तेः सत्त्वात् अत्र समुदाये एकार्थी भावात्मिका शक्तिः वर्तते। तस्याः शक्तेः पर्याप्ति संबंधेन अधिकरणं भवति समुदायः परमगार्ग्य इति समुदायः। अपर्याप्त्या अधिकरणं भवति केवलं गार्ग्य शब्द अपि इति वस्तुस्थितिः। तर्हि नागेश भट्टानाम् आशयः यत् कस्मिंश्चित् शब्दे अपर्याप्त्यापि यदि एकार्थी भावात्मिका शक्तिः भवति तदा तस्मात् वृत्तिः भवितुमर्हति। तत्र किं प्रमाणं? तर्हि प्रमाणम् उच्यते तद्धितार्थोत्तर पद समाहारे च इति सूत्रमेव प्रमाणम्। तद्धितार्थोत्तर पद समाहारे च इति सूत्रमेव प्रमाणम्। कथं कृत्वा प्रमाणम्?
तर्हि तद्धितार्थोत्तर पद समाहारे च इति सूत्रस्य कः अर्थः? तद्धितार्थ विषये उत्तर पदे च परतः समाहारे च वाच्ये दिक् संख्ये पूर्ववत्, अर्थात दिशावाचक शब्दः दिशावाचक शब्द प्रकृतिक समर्थ सुबंतम, संख्यावाचक शब्द प्रकृतिक समर्थ सुबंतम समर्थेन सुबंतेन सह समस्यते इति तस्य सूत्रस्य अर्थः। एवंच अनेन सूत्रेण उत्तर पदे परतः तत्पुरुष समासः विधीयते। यथा पंचनाव प्रियः, अत्र पंच नावः प्रियाः यस्य अथवा येषां, पंच नावः प्रियाः यस्य इति त्रिपद बहुव्रीहि समासः। तदनन्तरं तद्धितार्थोत्तर पद समाहारे च इति सूत्रेण प्रिय रूप उत्तर पदे परतः संख्यावाचक शब्द प्रकृतिक समर्थ सुबन्तस्य पंचन जस् इत्यस्य समर्थेन सुबन्तेन सह नौ जस् इत्यनेन सह तत्पुरुष समासः विधीयते। अत्र पंचनाव प्रिय इति बहुव्रीहि समासे एव एकार्थी भाव रूपम सामर्थ्यम अस्ति, पृथक पृथक सामर्थ्यम न वर्तते। अत्र पृथक पृथक सामर्थ्यम इत्युक्ते पंचनाव इत्यत्र एकम एकार्थी भाव रूपम सामर्थ्यम, पंचनाव प्रिय इत्यत्र अपरम एकार्थी भाव रूपम सामर्थ्यम तथा नास्ति। किंतु अत्र द्वौ समासौ स्तः, बहुव्रीहि समासः तदन्तः पाति तत्पुरुष समासः। पंचनाव प्रिय इत्यत्र पंचनाव इत्यत्र तत्पुरुष समासः स्वीकर्तव्यः समासांत टच प्रत्यय संपादनार्थम। यदि पंचनाव इत्यत्र तत्पुरुष समासः न स्यात् तथा च समासांत टच प्रत्ययः न स्यात्, यतः टच प्रत्ययः अत्र विधातव्यः वर्तते, अतः बहुव्रीहि समासान्तः पाति तत्पुरुष समासः अंगीकार्यः। किंतु पंचनाव प्रिय इत्यत्रैव पर्याप्ति संबंधेन एकार्थी भाव रूपम सामर्थ्यम अस्ति। पंचन जस् नौ जस् इत्यत्र तु पर्याप्ति संबंधेन एकार्थी भाव रूपम सामर्थ्यम न वर्तते। तर्हि पर्याप्ति संबंधेन विद्यमानम एव एकार्थी भाव रूपम सामर्थ्यम वृत्ति प्रयोजकम इति उच्यते। तर्हि अत्र पंचनाव इत्यत्र तत्पुरुष समास रूप वृत्तिः नैव स्यात्, यतोहि पंचनाव इत्युक्ते पंचन जस् नौ जस् इत्यत्र
पर्याप्ति संबंधेन विद्यमानम एकार्थी भाव रूपम सामर्थ्यम नास्ति। अतः अपितु अपर्याप्त्या तु विद्यमानं वर्तते। समुदाये विद्यमानम समुदाये पर्याप्ति संबंधेन विद्यमानम एकार्थी भाव रूपम सामर्थ्यम अपर्याप्त्या तद अवयवेषु अपि तिष्ठति इति प्रागस्माभिः विचारितमेव। तर्हि यदि पर्याप्ति संबंधेन वर्तमानमेव एकार्थी भाव रूपम सामर्थ्यम वृत्ति प्रयोजकम इति उच्यते, तर्हि पंचन जस नौ जस इत्यत्र पर्याप्ति संबंधेन विद्यमानम एकार्थी भाव रूपम सामर्थ्यम न वर्तते। पर्याप्ति संबंधेन विद्यमानम एकार्थी भाव रूपम सामर्थ्यम कुत्र अस्ति? पंचंजस नौजस प्रियजस इति त्रिपद बहुव्रीहि समासे एव वर्तमानं वर्तते। पंचंजस नौजस इत्यत्र बहुव्रीहि समासान्तः पाति तत्पुरुष समासे एकार्थी भाव रूपम सामर्थ्यम वर्तमानं न वर्तते पर्याप्ति संबंधेन। तथा च अत्र समासः न स्यात्। एवंच उत्तर पदे परतः तद्धितार्थोत्तर पद समाहारे च इति सूत्रेण समास विधानम एव व्यर्थम स्यात्। यतोहि उत्तर पदे परतः यत्र समासः विधास्यते तत्र सर्वत्रापि पूर्वं बहुव्रीहि समासः तदनन्तरं तत्पुरुष समासः संपादनीयः। यतोहि उत्तर पदं समास चर्मावयवे रूढं वर्तते। उत्तर पदम इत्युक्ते उत्तरंच तत्पदंच इति उत्तर पदम न, अपितु उत्तर पदम समास चर्मावयवे रूढं वर्तते। तर्हि यदि बहुव्रीहि समासः पूर्वं निष्पाद्यते त्रिपद बहुव्रीहि, तर्हि बहुव्रीहि समासे एव पर्याप्ति संबंधेन एकार्थी भाव रूपं सामर्थ्यम स्थास्यति। बहुव्रीहि समासांतर्गते तत्पुरुष समासे एकार्थी भाव रूपम सामर्थ्यम नैव स्थास्यति पर्याप्ति संबंधेन। तथा च उत्तर पदे परतः तद्धितार्थोत्तर पद समाहारे च इति सूत्रेण समास विधानम व्यर्थम स्यात् इति एकम। अपरंच अनुपसर्जनात् इति सूत्रम वर्तते स्त्री प्रत्यय। तत्र शेखर कृद्भिः भाष्य प्रमाणमपि उपन्यस्तं वर्तते यत् अपर्याप्त्या वर्तमानमपि एकार्थी भाव रूपं सामर्थ्यं वृत्ति प्रयोजकं भवति। इत्यर्थ स्वीकारे भाष्यमपि प्रमाणं वर्तते। अतः अधुना तद्भाष्यं कथं प्रमाणम् इति विषयान्तरं भवति। भवन्तः विद्वांसः अतः अनुपसर्जनात् इति सूत्रस्य शेखर ग्रन्थे मूले एव तत् सर्वं प्रतिपादितं वर्तते। अतः केवलं भवतां बोधाय स्मरणाय मया उक्तं, तत्र भवद्भिः शेखर ग्रन्थे द्रष्टुं शक्यते। अतः निष्कृष्य इत्युक्ते पर्याप्ति संबंधेन वर्तमानम् एकार्थी भाव रूपं सामर्थ्यमेव वृत्ति प्रयोजकम् इति वक्तुं न शक्यते।
उत्तर पदे परतः समास विधान सामर्थ्यात् अपर्याप्त्या विद्यमानमपि एकार्थी भाव रूपम साम वृत्ति प्रयोजकम भवति इति स्वीकार्यम्। एवंच परम गार्ग्य शब्दे कर्मधारय समासः वर्तते। समास वृत्तौ पर्याप्ति संबंधेन एकार्थी भाव रूपम सामर्थ्यम यद्यपि परम गार्ग्य इति समुदाय निष्ठम तथापि अपर्याप्ति संबंधेन एकार्थी भाव रूपम सामर्थ्यम केवलम गार्ग्य शब्दे अस्ति न वा अस्त्येव। यतोहि यत् पर्याप्ति संबंधेन समुदाये तिष्ठति तत् अपर्याप्त्या प्रत्येकम् अवयवेपि तिष्ठति। तर्हि पर्याप्ति संबंधेन परम गार्ग्य निष्ठम एकार्थी भाव रूपम सामर्थ्यम अपर्याप्त्या केवलम गार्ग्य शब्देपि अस्ति। अतः गार्ग्य शब्द निष्ठम अपर्याप्त्या विद्यमानम एकार्थी भाव रूपम सामर्थ्यमपि तद्धित वृत्ति प्रयोजकम भविष्यति। तस्मात् परम गार्ग्य घटक गार्ग्य शब्दादपि ययोश्च इति सूत्रेण फक् प्रत्ययः भवितुम् अर्हति। शय्यक जी क्या अवगतं महोदय? अवगतम्। अत्र सन्देहः अस्ति कश्चन? तत्र उत्तरपदे इत्यनेन यद् वैयर्थ्यं प्रतिपादितं तत्र तु पञ्चनाभप्रियः इत्यत्र त्रिषु एव समासः भवति। नाम उत्तरपदे परतः त्रयाणामेव समासः भवति। तर्हि तु अपर्याप्ते कथं तत्र सामर्थ्यं? एवं तत्रत्यां प्रक्रियां वदामि। अधुना उत्तरपदस्य अर्थः समासचर्मावयवः। समासस्य यः चर्मं पदं भवति तदेव उत्तरपदम् इत्यनेन विवक्षितम्। अधुना पश्यन्तु, तद्धितार्थोत्तरपद समाहारे च इति सूत्रस्य अर्थः तद्धितार्थ विषये उत्तरपदे परतः समाहारे च वाच्ये दिक् संख्ये प्रागवत् इति सूत्रस्य अर्थः। अधुना उत्तरपदे परतः दिक् संख्ये प्रागवत् इत्यस्य कः अर्थः? उत्तरपद शब्दस्य कः अर्थः कृतः? समासस्य चर्मावयवः। तर्हि उत्तरपदे परतः इत्यस्य अर्थः भवति समासस्य चर्मावयवे परतः। अयम् अर्थः खलु? आम्। तर्हि पञ्च नावः प्रियाः यस्य इति लौकिक विग्रहे पञ्चञ्जस् नौजस् प्रियजस् इति अलौकिक विग्रहे अत्र अनेकमन्य पदार्थे इति सूत्रेण त्रिपद बहुव्रीहि समासः पूर्वम्। एवंच पञ्चञ्जस् नौजस् प्रियजस् इत्यत्र कः समासः जातः? बहुव्रीहि समासः। त्रिपद बहुव्रीहि समासः एवं वक्तव्यं। कः समासः? त्रिपद बहुव्रीहि समासः। तर्हि बहुव्रीहि समासस्य चर्मावयवः चर्मं पदं किमस्ति? प्रिय प्रियजस्। चर्मं पदं किमस्ति? प्रियजस्। प्रियजस्। तस्मिन् परतः प्रियजस् इति चर्मावयवे परतः पञ्चञ्जस् नौजस् इत्यस्य
इत्यनयोः तद्धितार्थोत्तरपद समाहारे च इति सूत्रेण समासः वक्तव्यः वर्तते। तद्धितार्थोत्तरपद समाहारे च इति सूत्रेण उत्तरपदे परतः प्रियजस् इति उत्तरपदे परतः इदम् उत्तरपदं बहुव्रीहि समासस्य चर्मावयवः वर्तते। तर्हि बहुव्रीहि समासस्य चर्मावयवे प्रियजस् इति उत्तरपदे परतः तद्धितार्थोत्तरपद समाहारे च इति सूत्रेण कयोः पदयोः समासः चिकीर्षितः वर्तते? पञ्चञ्जस् नौ जस् इति अनयोः अनयोः पदयोः समासः चिकीर्षितः वर्तते। आम्। तर्हि अत्र पञ्चन जस् नौ जस् इत्यत्र एकार्थी भाव रूपं सामर्थ्यम् अस्ति। एकार्थी भाव रूपं सामर्थ्यं कुत्र वर्तते? बहुव्रीहि समासे। बहुव्रीहि समासः प्रिय शब्दान्त एव अस्ति। बहुव्रीहि समासः प्रिय शब्दान्त एव वर्तते। तर्हि समासे एव एकार्थी भाव रूपं सामर्थ्यं भवति। इदानीं बहुव्रीहि समासः कियत् पर्यन्तं वर्तते? प्रियपदान्तम्। प्रिय शब्दान्तमेव इत्युक्ते पञ्चञ्जस् नौजस् प्रियजस् एतावत् पर्यन्तं बहुव्रीहि समासः वर्तते। तर्हि एकार्थी भाव रूपं सामर्थ्यमपि कुत्र स्थास्यति? पर्याप्ति संबंधेन प्रिय शब्दान्तं यावत्। प्रिय शब्दान्तं यावत्। साधु, सत्यं। तर्हि अधुना पञ्चञ्जस् नौजस् इत्यत्र एकार्थी भाव रूपं सामर्थ्यम् अस्ति? नास्ति। पर्याप्ति संबंधेन न वर्तते। यदि यदि अयमेव नियमः स्यात् यत् पर्याप्ति संबंधेन वर्तमानमेव एकार्थी भाव रूपं सामर्थ्यं वृत्ति प्रयोजकं भवति, तर्हि पञ्चञ्जस् नौजस् इत्यत्र एकार्थी भाव रूपं सामर्थ्यं पर्याप्ति संबंधेन वर्तमानं न वर्तते, अपितु प्रिय शब्दान्त निष्ठमेव पर्याप्ति संबंधेन वर्तमानम् एकार्थी भाव रूपं सामर्थ्यम् अस्ति। पञ्चञ्जस् नौजस् इत्यत्र एकार्थी भाव रूपं सामर्थ्यं पर्याप्ति संबंधेन वर्तमानं न वर्तते इति कृत्वा अत्र तद्धितार्थोत्तर पद समाहारे च इति सूत्रेण प्रियजस् इति उत्तर पदे परतः पञ्चञ्जस् नौजस् इत्यनयोः पदयोः तत्पुरुष समासः न स्यात् एकार्थी भाव रूप सामर्थ्यस्य अभावात्। अवगतम्? आमाम्, इदानीम् अवगतम्। अतः तद्धितार्थोत्तर पद समाहारे च इति सूत्रेण उत्तर पदे परतः समास विधानात् ज्ञापकात् अपर्याप्त्यापि वर्तमानम् एकार्थी भाव रूपं सामर्थ्यं वृत्ति प्रयोजकं भवति इति स्वीकार्यम्। यदा स्वीक्रियते तर्हि भवतु पर्याप्ति संबंधेन पञ्चञ्जस् नौजस् इत्यत्र एकार्थी भाव रूपं सामर्थ्यं नास्ति, किन्तु अपर्याप्त्या तु वर्तते एव। अतः अपर्याप्त्या वर्तमानमपि एकार्थी भाव रूपं सामर्थ्यं तत्पुरुष समास रूप वृत्ति प्रयोजकं भवत्येव। अतएव पंचनाभ प्रियः इत्यादि प्रयोगाः जायन्ते। तर्हि प्रकृतस्थले परमगार्ग्यायणः इत्यत्र परमगार्ग्य शब्दे कर्मधारय समासः वर्तते। तर्हि पर्याप्ति संबंधेन अत्र एकार्थी भाव रूपं सामर्थ्यं परमगार्ग्य शब्दे वर्तते। अपर्याप्त्या
केवलं गार्ग्य शब्दे अस्ति न वा? अस्ति। अतः परम गार्ग्य घटक गार्ग्य शब्दादपि परम गार्ग्य घटक गार्ग्य शब्द निष्ठम अपर्याप्त्या वर्तमानम एकार्थी भाव रूपम सामर्थ्यम तद्धित वृत्ति प्रयोजकम भविष्यत्येव। अतएव परम गार्ग्य घटक गार्ग्य शब्दादेव सिद्धांते हक् प्रत्ययः स्वीक्रियते। अवगतम्? आम् अवगतम् आचार्य। सम्यक्तया अवगतं न वा? संकोचः न विधेयः। नावगतं आमाम् चेत् पुनः वक्ष्यामि। इदानीम् अवगतम्। राहुल जी? हाँ गुरुजी ठीक है। अच्छा गुरुजी एक बात, हाँ हाँ मतलब जहां जहां दो समास होता है, जैसे द्वंद्व गर्भ बहुब्री हो गया और कुछ कुछ समास होते हैं ना, वहां पर सभी जगह पे ऐसे ही होता है ना। पूर्वम यदि द्वंद्व समासम निष्पाद्य यदि बहुव्रीहि समासः अंगीक्रियते तदा तु द्वंद्व समासः प्रथमतया निष्पन्नः इति कृत्वा तत्र पर्याप्ति संबंधेन एकार्थी भाव रूपम सामर्थ्यम अस्ति इति वक्तुं शक्यते। यथा तुल्यास्य प्रयत्नम्, अच्छा तुल्यञ्च तुल्यश्च इति तुल्यौ, अत्र एकशेषः अंगीकृतः। एकशेषः अपि वृत्तेर्मध्ये गणितः वर्तते खलु। आम सत्यम वृत्तद्धित समासैक शेष सनाद्यन्त धातु रूपाः पंचवृत्तयः। तर्हि एकशेषेऽपि एकार्थी भाव रूपं सामर्थ्यं तिष्ठति। आम तर्हि सत्यम तुल्यञ्च तुल्यश्च इति तुल्यौ, आस्यञ्च प्रयत्नश्च इति आस्य प्रयत्नौ। अत्र बहुव्रीहि समास करणात् प्रागेव एकशेषः द्वन्द्वश्च निष्पन्नः वर्तते। तदनन्तरं तुल्यौ आस्य प्रयत्नौ यस्य वर्णद्वयस्य तत्तुल्यास्य प्रयत्नम् इति बहुव्रीहि समासः अंगीक्रियते। तर्हि अत्र यः एकशेषः वर्तते यश्च द्वन्द्वः अस्ति स एकशेषः द्वन्द्वो वा बहुव्रीहि समासात् प्रागेव निष्पन्नः। अतः एकशेषे द्वन्द्वे वा पर्याप्ति संबंधेन वर्तमानम् एकार्थी भाव रूपं सामर्थ्यम् अस्ति इति वक्तुं शक्यते। किन्तु यत्र पूर्वं बहुव्रीहि समासः एव जातः तदनन्तरं तत्पुरुष समासः विधातव्यः वर्तते। तत्र बहुव्रीहि समासस्य ये अवयवाः वर्तन्ते तेषु मध्ये एव तत्पुरुष समासः विधातव्यः अस्ति। अत्र पश्यन्तु, पंच नावः प्रियाः यस्य, अत्र पंचञ्जस् नौजस् प्रिया प्रियजस् इति अलौकिक विग्रहे पूर्वं बहुव्रीहि समासः कृतः। अधुना बहुव्रीहि समासानन्तरं तद्धितार्थोत्तर पद समाहारे च इति सूत्रेण तत्पुरुष समासः वक्तव्यः वर्तते। इदानीं बहुव्रीहि समासे एव पर्याप्ति संबंधेन एकार्थी भाव रूपं सामर्थ्यं स्थास्यति। बहुव्रीहि समासावयवयोः पदयोः एकार्थी भाव रूप सामर्थ्यं पर्याप्ति संबंधेन न स्थास्यति। बहुव्रीहि समासस्य अवयवाः अत्र प्रकृतस्थले त्रीणि पदानि सन्ति। पंचञ्जस् नौजस् प्रियजस्। तर्हि पर्याप्ति संबंधेन तृतय पर्याप्तमेव
एकार्थी भाव रूपम सामर्थ्यम अस्ति, न तु द्वयोः पदयोः पंचञ्जस् नौजस् इत्यनयोः पदयोः पर्याप्ति संबंधेन वर्तमानम् एकार्थी भाव रूपम सामर्थ्यम। अतः भवद्भिः एवं वक्तुं शक्यते यत्र पूर्वं बहुव्रीहि समासः जातः, बहुव्रीहि समासान्तर्गतः काचित् वृत्तिः अपेक्षते, सा कृद्वृत्तिः भवतु तद्धित वृत्तिः वा भवतु, तर्हि तादृश वृत्ति प्रयोजकं पर्याप्त्या एकार्थी भाव रूपम सामर्थ्यम न भवति इति वक्तुं शक्यते। अत्र यः समासान्त प्रत्ययः सोपि तद्धित संज्ञकः वर्तते, तर्हि अत्र बहुव्रीहि समासान्तः पाति पदयोर्मध्ये इत्युक्ते पंचञ्जस् नौजस् इत्यनयोः पदयोः मध्ये बहुव्रीहि तत्पुरुष समासः चिकीर्षितः वर्तते। अपरश्च समासान्त टच प्रत्ययः अपि चिकीर्षितः वर्तते। समासान्तः प्रत्ययः अपि तद्धिताधिकारे तद्धित इत्यस्य अधिकारे पठितः वर्तते। अतः अत्र द्वे वृत्ति चिकीर्षिते स्तः। तर्हि वृत्तिद्वय प्रयोजकं पर्याप्ति संबंधेन वर्तमानम् एकार्थी भाव रूपम सामर्थ्यम नास्ति, अपर्याप्त्यापि वर्तमानम् एकार्थी भाव रूपम सामर्थ्यम वृत्ति प्रयोजकं भवत्येव। अवगतम राहुल जी? हाँ गुरुजी। हाँ, तर्हि अधुना प्रकृतम अनुसरामः। प्रत्ययान्त तदादि पर्युदासस्य प्रयोजनं सिद्धान्तिना बहुपटवः इत्यत्र अभीष्ट स्वर सिद्ध्यर्थं प्रत्ययान्त तदादि पर्युदासः कर्तव्यः इति सिद्धान्तिना उक्तमासीत्। अधुना पूर्व पक्षी वदति यत् भवद्भिः प्रयोजनं कथं निरूपितं, यत् पटु जस् इत्यस्मात् समर्थ सुबन्तात् विभाषा सुपो बहुच पुरस्तात् तु अनेन सूत्रेण बहुच प्रत्ययः कृतः। एवंच बहुपटु जस् इति स्थिते चितः इति सूत्रेण सप्रकृतिकस्य समुदायस्य अन्तावयवः यः अच् तस्य उदात्तत्वं संपाद्य सुपोधातु प्रातिपदिकयोः इति सूत्रेण प्रातिपदिकावयवत्वात् जसः लुकंच कृत्वा पुनः बहुपटु शब्दात् जस् प्रत्ययम् उत्पाद्य अनुदात्त स्वरः कृतः इति भवतां प्रक्रिया। विस्तरेण प्रक्रिया ह्यः निरूपिता। अत्र सिद्धांत पूर्व पक्षी वदति यत् बहुपटु जस् यदा जस् प्रत्यय प्रातिपदिक संज्ञा अपि न जाता वर्तते, जस् प्रत्ययस्य लुग् अपि न जातः वर्तते, तदानीमेव अत्र बहुपटु जस् इत्यवस्थायामेव अनुदात्तौ सुप्पितौ इति सूत्रेण जसः अकारस्य अनुदात्त स्वरस्य प्राप्तिः अस्ति न वा? राहुल जी, न श्रूयते?
हरिओम। हाँ गुरुजी। अनुदात्तौ सुप्पितौ सुप्रत्ययस्य अवयवः यः अच्, पितः अवयवश्च यः अच् स अनुदात्तः भवति इति सूत्रस्य अर्थः। तर्हि बहुपटु जस् यदा जस् प्रत्ययस्य लुक् न जातः वर्तते, बहुपटु जस् इत्यस्य प्रातिपदिक संज्ञा न कृता वर्तते, तदानीमेव अनुदात्तौ सुप्पितौ इति सूत्रेण अनुदात्त स्वरस्य प्राप्तिः अस्ति न वा? अस्ति। अस्ति अस्ति। एवंच सिद्धान्तिना किं कृतं, यद्यपि तदानीमपि जसः अकारस्य अनुदात्त प्राप्तिः आसीत्, किन्तु अनुदात्तौ सुप्पितौ इति सूत्रं प्रबाध्य चितः इति सूत्रेण चित् प्रकृतिक समुदायान्तस्य चित् प्रत्ययस्य या प्रकृतिः तदन्त समुदायस्य अन्ताव्यवस्य अचः उदात्तः विहितः। अधुना पूर्वपक्षी कथयति यत् चितः इति सूत्रं वर्तते। तर्हि चित् यः प्रत्ययः तस्य अन्त्यस्य अचः उदात्तो भवति, अयमेव अर्थः। भवद्भिः चित् प्रत्यय प्रकृतिक समुदायान्तस्य अचः उदात्तः भवति, एतादृशः सूत्रार्थः कथं सम्पादितः? चितः सप्रकृतेर् बहुवकजर्थम् इति वार्तिकानुरोधात्। यतोहि चितः इति सूत्रे एकं वार्तिकं पठितम्। चितः सप्रकृतेर् बहुवकजर्थम् इति वार्तिकम्। तर्हि अधुना वार्तिककारमस्ते चित् प्रत्ययस्य या प्रकृतिः तदन्तः यः समुदायः तस्य अन्ताव्यवस्य अचः चितः इति सूत्रेण उदात्त स्वरः भवतु, किन्तु भगवतः पाणिनेः यत् सूत्रं वर्तते चितः, तत्र प्रत्यय इत्यस्य अधिकारात् चित् प्रत्ययस्य अन्त्यस्य अचः उदात्तः भवति, अयमेव अर्थः। एवंच बहुपटवः इत्यत्र चित् वर्तते बहुच् प्रत्ययः, तस्य अन्ताव्यवः अच वर्तते हकारोत्तरवर्ती उकारः, तस्यैव उदात्तः स्यात्। जस् प्रत्यय घटक अकारस्य तु अनुदात्तौ सुप्पितौ इति सूत्रेण अनुदात्त स्वर एव स्यात्। अतः इदानीं बहुपटु जस् इत्यस्य प्रातिपदिक संज्ञा न भवति, तदापि सूत्रकार मते चितः इति सूत्रेण जस् प्रत्ययावयव अकारस्य उदात्तत्वं विधातुं न शक्यते। बहुच प्रत्ययावयवस्य हकारोत्तरवर्ती उकारस्य एव उदात्तत्वं चितः इति सूत्रेण कर्तुं शक्यते। सूत्रकार मते चितः अनुदात्तौ सुप्पितौ इत्यनयोः सूत्रयोः बाध्य बाधक भाव एव नास्ति। बाध्य बाधक भावः समानाश्रये एव भवति। समानाश्रये इत्युक्ते उत्सर्गापवादयोः यत्र समान विषयकत्वं भवति तदा एव बाध्य बाधक भावः।
भिन्न विषयकत्वे तु बाध्य बाधक भावः न भवति। यथा आद्गुण इति सूत्रस्य इको यणचि इति सूत्रेण बाधः इति केनचित् उच्यते, न उच्यते। यतो हि आद्गुण इति सूत्रम् अवर्णात् अचि परतः पूर्वपरयोः स्थाने गुणं विधत्ते। इकः अचि परतः संहितायां विषये इको यणचि इति सूत्रेण यणादेशः विधीयते। तर्हि अत्र समान विषयकत्वमेव नास्ति। गुणः पूर्वपरयोः स्थाने, यणादेशः अचः पूर्ववर्तिनः इकपदबोध्यस्य वर्णस्य स्थाने भवति। अतः समान विषयकत्वाभावात् अत्र बाध्यबाधक भावः न भवति। तर्हि चितः इति सूत्रं वर्तते, तेन सूत्रेण चितः अन्त्यस्य अचः उदात्तत्वं विधीयते। तर्हि चित् वर्तते बहुच, न तु बहु पटु जस्। अयं समुदायः चित् नास्ति। चित् वर्तते केवलं बहुच प्रत्ययः, तस्य अन्ताव्यवः अच वर्तते हकारोत्तरवर्ती उकारः। तर्हि चितः इति सूत्रेण अन्ताव्यवस्य अचः उकारस्य स्थाने उदात्तस्वरः। अनुदात्तौ सुप्पितौ इति सूत्रेण सुप्रत्ययाव्यवस्य जसः अकारस्य अनुदात्तम्। तर्हि अत्र भिन्न विषयकत्वम् अस्ति, समान विषयकत्वं वा? भिन्न विषयकत्वम्। यतो हि चितः इति सूत्रस्य उद्देश्यं भिन्नम्। भिन्न विषयकत्वं कदा उच्यते? यदा सूत्राणां विषयः भिद्यते तदा भिन्न विषयकत्वम्। चितः इति सूत्रस्य अधुना उद्देश्यं भवति चित् प्रत्ययस्य अन्ताव्यवः अच्। प्रकृतस्थले चित् प्रत्ययः वर्तते बहुच प्रत्ययः, तस्य अन्ताव्यवः अच् अस्ति उकारः। तस्य चितः इति सूत्रेण उदात्तत्वम्। अनुदात्तौ सुप्पितौ इति सूत्रस्य उद्देश्यं वर्तते सुप् पित पित् एतौ उद्देश्य भूतौ वर्तेते। तर्हि अनुदात्तौ सुप्पितौ इति सूत्रेण जस् प्रत्ययाव्यवस्य आकारस्य अनुदात्तस्वरः। तर्हि इदानीं विषय भेदः वर्तते, अतः बाध्य बाधक भावः न भविष्यति। बहुपटु जस् इत्यस्य प्रातिपदिक संज्ञायाः अभावेपि अनुदात्तौ सुप्पितौ इति सूत्रस्य प्रवृत्त्या जस् प्रत्ययाव्यवस्य अकारस्य अनुदात्तत्वे गुणे अवादेशे बहुपटवः इत्यत्र बकारोत्तरवर्ती अकारः उदात्तः स्यादेव। अतः अत्र अभीष्ट स्वरस्य अनापत्तिः नास्ति। तस्मात् प्रत्ययान्त तदादि पर्युदासस्य बहुपटवः इत्यत्र अभीष्ट स्वर सिद्धिः प्रयोजनम् इति वक्तुं न शक्यते इति पूर्वपक्षिणा उच्यते। वस्तुतः सिद्धान्तः अयमेव वर्तते, यदा चितः इति सूत्रस्य भाष्यं द्रक्ष्यते तदा चितः सप्रकृतेर् बहुवकजर्थम् इति भगवता भाष्यकारेणैव उक्तं वर्तते। अतः उत्तरोत्तरं मुनीनां प्रामाण्यम् इति नियमात् चितः अन्त्यस्य अचः उदात्तस्वरः भवति इति तु न अर्थः सिद्धान्ते, अपितु चित् प्रत्ययस्य या प्रकृतिः तदन्तः यः समुदायः तस्य अन्ताव्यवस्य अचः उदात्तस्वरो भवति। अयमेव अर्थः। इदानीं विषयभेदः न वर्तते। चित् प्रत्ययस्य प्रकृतिः वर्तते पटुजस्, तदन्त समुदायः बहुपटुजस्, तस्य अन्ताव्यवः अच् अस्ति जस् प्रत्ययावयव अकारः,
तस्य उदात्त स्वरः अपि प्राप्तः एवं च अनुदात्तौ सुप्पितौ इति सूत्रेण अनुदात्त स्वरस्यापि प्राप्तिः वर्तते। तर्हि अत्र एकस्यैव जस् प्रत्ययावयवस्य अकारस्य उभौ अपि स्वरौ प्राप्तौ स्तः, अतः अत्र बाध्य बाधक भावः सिद्धान्ते भवति। किन्तु पूर्वपक्षिणाम् आशयः यत् वार्तिककार मते बाध्य बाधक भावः भवतु, किन्तु सूत्रकार मते बाध्य बाधक भावः न भवति। यतोहि सूत्रकारेण तु चितः इत्येव सूत्रं प्रणीतम्, अनुदात्तौ सुप्पितौ इत्येव सूत्रं प्रणीतम्। तर्हि सूत्र घटक पदेन तु अयमेव अर्थः लभ्यते यत् चितः अन्त्यस्य अचः उदात्तः भवति। तर्हि अत्र प्रकृतस्थले तु चित् प्रत्ययः बहुच प्रत्यय एव अस्ति, बहुपटु जस् अयं समुदायः न वर्तते इति कृत्वा विषय भेदात् बाध्यबाधक भावो न भविष्यति। तथा च अभिष्टस्य अनुदात्त स्वरस्य सिद्धिः भविष्यत्येव इति पूर्वपक्षिणा स्वाशयः उच्यते। तदुपरि सिद्धान्तिना अन्यत् प्रयोजनम् उच्यते यत् प्रत्ययान्त तदादि पर्युदासस्य अन्यत् प्रयोजनं वर्तते। किम् अन्यत् प्रयोजनं? तर्हि सिद्धान्तिना उच्यते, सावधानतया श्रोतव्यम्। सिद्धान्तिना उच्यते, हे विद्वन् बहुपटो नः आचार्यः, हाँ आचार्यः, हाँ चितः इति सूत्रेण हाँ प्रकृति विशिष्टस्य चितः अन्तावयवस्य अचः अन्त्यत्व विशिष्टस्य अचः उदात्तः भवति। हाँ एवं एवं अयम् अर्थः सिद्धान्ते स्वीकृतः वर्तते वैयाकरणैः। हाँ एवञ्च पूर्वपक्षिभिः अपि स्वीकर्तव्यः भविष्यति यतोहि तथैव प्रयोगः दृश्यते, तथैव स्वरः दृश्यते। अधुना पूर्वपक्षी वदति यत् भगवतः पाणिनेः सूत्रं किमस्ति? चितः। एवं तर्हि चकारः इत्यस्य असौ चित् तस्य चितः, तर्हि चितः अन्त्यस्य अचः उदात्तः भवति। सूत्र घटक पदेन अयमेव अर्थः लभ्यते। सत्यम्। अधुना पूर्वपक्षी वदति यत् वार्तिककार मते भाष्यकार मते वा चितः सप्रकृतेः अन्त्यस्य अचः उदात्तः स्यान्नाम, किन्तु सूत्रकार मते तथा अर्थः न वर्तते। एवं अतः सूत्रकार मते अभिष्ट स्वरस्य सिद्धि भविष्यति। एवं तद् अवगतम् आचार्यः। हाँ तद् अवगतम्। किन्तु अस्माकं तु वैयाकरणानां यथोत्तरं मुनीनां प्रामाण्यम् इति कृत्वा भाष्यकारैः चितः सप्रकृतेर् बहुवकजर्थम् इति वार्तिकम् उक्तं वर्तते। अतः चित् प्रत्ययस्य या प्रकृतिः तदन्तः यः समुदायः तस्य अन्तावयवस्य अचः उदात्त स्वरो भवति। अयमेव अर्थः चितः इति सूत्रस्य स्वीक्रियते। किन्तु पूर्वपक्षी वदति यत् भगवता पाणिनिना यत् सूत्रं विरचितं चितः तेन सूत्र घटक पदेन अयम् अर्थः न लभ्यते। सत्यम् आचार्यः। किन्तु अतः भाष्यकार मते वार्तिककार मते वा बाध्यबाधक भावः भवतु, किन्तु सूत्रकार मते चितः अनुदात्तौ सुप्पितौ इत्यनयोः सूत्रयोर्मध्ये बाध्यबाधक भावः नास्ति। अस्तु आचार्यः, अवगतम्? अवगतम् अवगतम्। तदुपरि सिद्धान्ती वदति यत् अस्तु अन्यत् प्रयोजनं वदामि।
हे विद्वन् बहुपटो नः पश्य। अत्र बहुवचनस्य वस् नसौ इति सूत्रेण नस् आदेश विधानार्थम अर्थवत् सूत्रे प्रत्ययान्त तदादि पर्युदासः आवश्यकः। कथम इति चेत् अत्र प्रक्रिया का वर्तते इति प्रक्रियाम् उक्त्वा तदनन्तरं प्रत्ययान्त तदादि पर्युदासाभावे अयं प्रयोगः न सेत्स्यति इति वक्ष्यामि। प्रक्रियां वदामि। हे विद्वन् बहुपटो अस्मान् पश्य इति स्थिति वर्तते। अत्र विद्वन् इत्यस्य आमंत्रित संज्ञा भवति, एवंच बहुपटो इत्यस्य च आमंत्रित संज्ञा भवति, तथा च आमंत्रितं पूर्वम् अविद्यमानवत् इति सूत्रेण पूर्वम् आमंत्रितम् अविद्यमानवत् भवति इति तस्य सूत्रस्य अर्थः। तर्हि अत्र विद्वन् इति यद् आमंत्रितं वर्तते तस्यापि अविद्यमानवत् भावः प्राप्तः, यदपि तदपि बहुपटो इत्यस्मात् पूर्वं वर्तते। अतः आमंत्रितं पूर्वम् आमंत्रितम् अविद्यमानवत् स्यात्। तर्हि पूर्वम् आमंत्रितम् इत्यनेन विद्वन् इत्यस्य ग्रहणं कर्तुं शक्यते। अतः तस्यापि अविद्यमानवत् भावस्य प्राप्तिः, एवंच अस्मान् इत्यपेक्षया बहुपटो इत्यपि पूर्वं वर्तते, अतः तस्यापि अविद्यमानवत् भावस्य प्राप्तिः अस्ति। अस्यां च स्थितौ नामंत्रिते समानाधिकरणे सामान्यवचनम्, नामंत्रिते समानाधिकरणे सामान्यवचनम् इति सूत्रेण अविद्यमानवद् भावस्य प्रतिषेधो भवति। तस्य सूत्रस्य अर्थः कः? समानाधिकरणे आमंत्रिते सामान्यवचनं न अविद्यमानवत्। तर्हि हे विद्वन् बहुपटो, विद्वन् इत्यत्र का विभक्तिः वर्तते? प्रथमा विभक्तिः। संबोधने च इति सूत्रेण अत्र प्रथमा विभक्तिः। बहुपटो इत्यत्रापि का विभक्तिः वर्तते? प्रथमा विभक्तिः। एवंच सामान्यवचनम् इत्युक्ते विशेषणवाचकं पदम्। तर्हि अत्र विशेषणवाचकं पदं भवति विद्वन् इति। तर्हि समानाधिकरणे आमंत्रिते परतः सामान्यवचनं न अविद्यमानवत्। अस्मिन् सूत्रे आमंत्रितं पूर्वम् अविद्यमानवत् इत्यस्मात् सूत्रात् अविद्यमानवत् इति पदस्य अनुवृत्तिः। तर्हि न आमंत्रिते समानाधिकरणे सामान्यवचनम् इति सूत्रं वर्तते। अत्र अविद्यमानवत् इत्यस्य अनुवृत्तिः। तर्हि समानाधिकरणे आमंत्रिते परतः
सामान्य वचनम न अविद्यमानवत् इति सूत्रस्य अर्थः लभ्यते। समानाधिकरणे आमन्त्रिते इत्यत्र औपश्लेषिकाधिकरण सप्तमी अस्ति। तर्हि समानाधिकरण आमंत्रिता व्यवहित पूर्वत्व विशिष्टम सामान्य वचनम अविद्यमानवन्न इति सूत्रस्य अर्थः। तर्हि अत्र समानाधिकरण आमंत्रितम भवति बहुपटो तदव्यवहित पूर्वत्व विशिष्टम सामान्य वचनम भवति विद्वन् इति तस्य अविद्यमानवद् भावस्य प्रतिषेधः क्रियते। एवंच यदा अविद्यमानवद् भावस्य प्रतिषेधः तर्हि अविद्यमानवद् भावस्य प्रतिषेधः इत्युक्ते निषेधः। तर्हि किम् आगतम्? अविद्यमानस्य प्रतिषेधः भवति चेत् विद्यमानस्य प्रसक्तिः, अविद्यमानस्य प्रतिषेधः चेत् विद्यमानम् अस्ति इत्यत्र पर्यवसानम्। यथा घटाभावस्य प्रतिषेधः क्रियते चेत् कस्य उपलब्धिः बोध्यते? घटस्य। घटस्य। सत्यं। यथा अत्र प्रकोष्ठे घटाभावो नास्ति इत्युक्ते घटः अस्ति। तर्हि अविद्यमानवद् भावस्य प्रतिषेधः, अविद्यमानवद् भावो न भवति इत्युक्ते आमन्त्रितं विद्यमानं भवति, अयमर्थः। तथा च विद्वन् इत्यस्य अविद्यमानवद् भावस्य प्रतिषेधः, तथा च विद्वन् इत्यस्य विद्यमानवद् भावः आगतः। तथा च बहुवचनस्य वस्नसौ पदात् परस्य अपादादि स्थितस्य द्वितीया चतुर्थी बहुवचनस्थस्य द्वितीया चतुर्थी षष्ठी बहुवचनान्तस्य युष्मत् शब्दस्य अस्मत् शब्दस्य च क्रमेण बह वस् नस् एतौ आदेशौ स्तः इति बहुवचनस्य वस्नसौ इति सूत्रस्य अर्थः। अत्र पदं भवति विद्वन् इति पदं। तव तदवधिक उत्तरत्व विशिष्टः द्वितीया बहुवचनान्त युष्मत् शब्दः अस्मान् इति अस्ति न वा? राहुल जी? हाँ है। हाँ आम्। हाँ अस्ति। एवंच अपादादि स्थित पद पादस्य आदौ स्थितः वर्तते अथवा नास्ति? नास्ति। हाँ साधु, नास्ति। तर्हि अपादादि स्थितः, पाद इत्युच्यते कस्यचित् पाद इत्युक्ते एकस्मिन् श्लोके चत्वारः पादाः भवन्ति। तर्हि प्रथम पादे यः प्रथमः शब्दः स पादादौ स्थितः इति कथ्यते। हे विद्वन् बहुपटो नः, हे विद्वन् बहुपटो अस्मान् पाहि। अत्र यदि अयम् एकः पादः अस्ति चेत् अस्य पादस्य आदौ स्थितः वर्तते विद्वन् इति, न तु अस्मान् इति। अस्मान् तु मध्ये अस्ति। अतः अपादादि स्थितः द्वितीया बहुवचनान्त युष्मद् शब्दः वर्तते, तस्य स्थाने नः आदेशः भवति। तथा च हे विद्वन् बहुपटो नः पाहि इति प्रयोगः सिद्ध्यति। सिद्धि प्रक्रिया अवगता? उत्तम जी? गुरुजी थोड़ा अभी समस्या हो रहे हैं यहाँ पे नेट का। मम शब्दः श्रूयते न वा?
मध्ये मध्ये ध्वनिभङ्गः भवति। सर्वेषाम् अयमेव क्लेशः अस्ति वा सर्वैः श्रोतुं शक्यते? श्रोतुं मया तु श्रोतुं शक्यते। राहुल जी? क्लेशः भवति। हाँ गुरुजी, श्रोतुं शक्यते। तर्हि प्रक्रिया अवगता न वा? आम् आम् महोदय। हाँ साधु। इदानीं यदा प्रत्ययान्त तदादि पर्युदासः न क्रियते तदा हे विद्वन् बहुपटो नः पश्य इत्यत्र अस्मान् इत्यस्य स्थाने बहुवचनस्य वस्नसौ इति सूत्रेण नस् आदेशः भवितुं नार्हति। कथम् इति कृत्वा तदेव प्रतिपादयामि। अत्र यदा प्रत्ययान्त तदादि पर्युदासः न क्रियते तदा ईषद् ऊनः पटुः बहुपटुः तस्य संबोधने हे बहुपटो इति रूपम्। अधुना पटु सु इत्यस्मात् समर्थ सुबन्तात् बहुज प्रत्ययः। अधुना बहुपटु सु इत्यस्य प्रातिपदिक संज्ञा न वर्तते यतोहि अर्थवत् सूत्रे प्रत्ययान्त तदादि पर्युदासः नास्ति। प्रत्ययान्त पर्युदासः एव वर्तते। तथा च बहुपटुसु अयं समुदायः प्रत्ययान्त एव प्रत्ययान्त भिन्नः न वर्तते। तथा च बहुपटुसु इत्यस्य प्रातिपदिक संज्ञा न जाता। अधुना पटु शब्दादेव सुप्रत्ययः विहितः वर्तते। बहुपटु सु इत्यत्र यः सुप्रत्ययः स पटु शब्दादेव विहितः अस्ति। बहुपटु शब्दात् न विहितः यतोहि पटु सु इत्यस्मात् पूर्वं पटु शब्दात् सुप्रत्ययः तदनन्तरं पटु सु इत्यस्मात् समर्थ सुबन्तात् सुपो विभाषा सुपो बहुच पुरस्तात् पु इति सूत्रेण बहुच प्रत्ययः। एवंच पटु शब्दादेव सुप्रत्ययः विहितः वर्तते। बहु पटु शब्दात् सुप्रत्ययः न विहितः। तथा च संबोधन विभक्त्यन्तस्य बहुपटो इत्यस्य आमंत्रित संज्ञा न स्यात् यतोहि आमंत्रित संज्ञा विधायकं सूत्रं वर्तते सामंत्रितम्। तस्य सूत्रस्य अर्थः संबोधने या प्रथमा तदन्त तदाद्यम् आमंत्रित संज्ञं भवति। संबोधन प्रथमांत तदाद्यन्तम् आमंत्रित संज्ञं भवति। तथा च संबोधने प्रथमा वर्तते सुविभक्ति तदन्त तदादि केवलं पटुसु अयमेव अस्ति। बहुपटुसु अयं न वर्तते। संबोधने या प्रथमा तदन्त तदाद्यम् आमंत्रितं भवति इति सामंत्रितम् इति सूत्रस्य अर्थः। तर्हि संबोधने प्रथमा विभक्तिः केवलं पटु शब्दादेव जाता वर्तते। अतः संबोधने या प्रथमा सु तदन्त तदाद्यम् भवति पटुसु तस्य सामंत्रितम् इति सूत्रेण आमंत्रित संज्ञा।
बहुपटुषु इत्यस्य आमंत्रित संज्ञा भवितुं नार्हति यतो हि संबोधने या प्रथमा सु तदंत तदाद्यम बहुपटुषु इति न वर्तते। तदंत तदाद्यम इत्यस्य अर्थः प्रथमा विभक्तेः प्रकृतिः आद्यावयवः यस्य समुदायस्य स समुदायः संबोधन प्रथमांत तदादि समुदायः। तर्हि संबोधने विहितस्य सुप्रत्ययस्य प्रकृतिः पटु शब्द केवल पटु शब्दः वर्तते अथवा बहुपटु शब्दः। बहुपटु पर शब्दः नास्ति यतो हि पटु शब्दादेव सुप्रत्ययम् उत्पाद्य तदनन्तरं बहुच प्रत्ययः कृतः। अतः सुप्रत्ययस्य प्रकृतिः केवलं पटु शब्द एव वर्तते। तस्मात् संबोधन प्रथमांत तदादि भवति पटु सु तस्य आमंत्रित संज्ञा स्यात्। बहुपटुषु इत्यस्य आमंत्रित संज्ञा न स्यात्। एवञ्च बहुपटो इत्यत्र आमंत्रित संज्ञकं पदं किमस्ति? पटो। हाँ सत्यं पटुषु। अधुना हे बहुपटो इति यदा गुणं कृत्वा उच्यते तदा अत्र आमंत्रित संज्ञकं पदं किमस्ति? हे पटो इति। हाँ पटो इति वर्तते। साधु सत्यम्। इदानीं हे विद्वन् बहुपटो नः पश्य इत्यत्र आमंत्रितं वर्तते बहुपटो घटकपटु पटो इति। तथा च नामंत्रिते समानाधिकरणे सामान्यवचनम् इति सूत्रेण विद्वन् इत्यस्य अविद्यमानवद्भावस्य प्रतिषेधः न स्यात्। कथं? यतो हि नामंत्रिते समानाधिकरणे सामान्यवचनम् इति सूत्रस्य अर्थः भवति समानाधिकरण आमंत्रिताव्यवहित पूर्वत्व विशिष्टं यत् सामान्यवचनम् तत् अविद्यमानवन् न भवति। तर्हि अत्र विद्वन् बहुपटो अत्र समानाधिकरणम् इत्युक्ते समान विभक्त्यन्तम् आमंत्रितं वर्तते पटो तदव्यवहित पूर्वत्व विशिष्टं सामान्य वचनं विद्वन् इति न भवति। मध्ये बहुच प्रत्ययस्य व्यवधानं वर्तते। समानाधिकरण आमंत्रिताव्यवहित पूर्वत्व विशिष्टं विद्वन् इति न भवति यतो हि मध्ये बहुच प्रत्ययस्य व्यवधानं वर्तते। तथा च आमंत्रितं पूर्वम् अविद्यमानवत् इति सूत्रेण विद्वन् इत्यस्यापि अविद्यमानवद्भावः स्यात्। एवञ्च पटो इत्यस्यापि अविद्यमानवद्भावः स्यात्। तथा च विद्वन् इति पदं नास्ति इत्यर्थः, पटो इति पदं नास्ति इत्यर्थः। एवञ्च केवलम् अस्मान् पाहि इयमेव स्थितिः वर्तते। तर्हि अयम् अस्मान् इति द्वितीया बहुवचनान्त अस्मत् शब्दः पादस्य आदौ आगतः न वा? आगत एव। यदा विद्वन् इत्यस्य अविद्यमानवद्भावः भवति, पटो इत्यस्य अविद्यमानवद्भावः भवति, तदा अस्मान् इति द्वितीया बहुवचनान्त अस्मत् शब्दः पादादौ स्थितः एव वर्तते। एवञ्च तस्य स्थाने बहुवचनस्य बस्नसौ इति सूत्रेण नसादेशः न स्यात्। तथा च
हे विद्वन् बहुपटो नः पश्य इति प्रयोगस्य विलयापत्तिः एव स्यात्। अतः अर्थवत् सूत्रे प्रत्ययान्त तदादि पर्युदासः करणीयः। यदा प्रत्ययान्त तदादि पर्युदासः क्रियते तदानीं तु पटुसु इत्यस्मात् बहुच प्रत्यय स्वीकारे बहुपटुसु इति स्थिते तस्य प्रत्ययान्त तदादि भिन्नत्वात् अर्थवत् सूत्रेण प्रातिपदिक संज्ञायां सुपो धातु प्रातिपदिकयोः इति सूत्रेण सुप्रत्ययस्य लुकि कृते पुनः एकदेश विकृतम् अनन्यवत् इति सूत्रेण इति न्यायेन बहुपटु इत्यस्य प्रातिपदिक संज्ञायां ततः सुप्रत्यये कृते बहुपटु शब्दात् सुप्रत्यये कृते संबोधने इदानीं बहुपटु सु अयं समुदायः संबोधन प्रथमान्त तदादि भवति। अतः सामन्त्रितम् इति सूत्रेण बहुपटु सु इत्यस्य आमंत्रित संज्ञा अर्थात हे बहुपटो इत्यस्य आमंत्रित संज्ञा भवति। तथा च हे विद्वन् बहुपटो नः अस्मान् पाहि इत्यत्र समानाधिकरणम् आमंत्रितं भवति हे बहुपटो इति तदव्यवहित पूर्वत्व विशिष्टम् आमंत्रितं भवति विद्वन् इति तस्य अविद्यमानवद्भावस्य प्रतिषेधः भवति। तथा च अस्मान् इति द्वितीया बहुवचनान्त अस्मत् शब्दः पादादौ स्थितो न भवति इति कृत्वा तस्य स्थाने बहुवचनस्य वस् नसौ इति सूत्रेण नस् आदेशः भवति। अतएव तत्र हे विद्वन् बहुपटो नः पाहि इति प्रयोगः सिद्ध्यति। एवञ्च एतादृश प्रयोग एव प्रत्ययान्त तदादि पर्युदासे प्रमाणं वर्तते इति सिद्धान्तिना उच्यते। तदनन्तरं द्वितीयः दोषः यदि बहुपटु शब्दात् बहुपटु इत्यस्मात् सुप्रत्ययः यदि न क्रियते तथा च बहुपटु सु इत्यस्य पद संज्ञानस्य यतोहि पद संज्ञा विधायकं सूत्रं सुप्तिङन्तं पदम् इति सूत्रम् तस्य अर्थः सुबन्त तदादेः तिङन्त तदादेश्च पद संज्ञा भवति। तर्हि बहुपटु सु इति स्थिते सुबन्त तदादि भवति पटुसु अयमेव समुदायः बहुपटुसु अयं समुदायः सुबन्त तदादि न भवति। अतः तस्य पद संज्ञापि न स्यात्। पद संज्ञायाः अभावे अपदं न प्रयुञ्जीत इति निषेध प्रसक्त्या बहुपटु शब्दस्य लोके प्रयोग एव न स्यात् इति एकः दोषः। द्वितीयः दोषः भवन्तः बहुपटवः पान्तु भवन्तः बहुपटवः पान्तु अत्र आमन्त्रितस्य पदात् परस्य आमन्त्रितस्य निघातः स्यात् इत्यर्थकेन आमन्त्रितस्य च इति सूत्रेण बहुपटो इत्यस्य निघातस्वरः न स्यात्। बहुपटो इत्यस्य इत्युक्ते टकारोत्तरवर्ती ओकारस्य स्थाने निघातस्वरः न स्यात्। अतः अर्थवत् सूत्रे प्रत्ययान्त तदादि पर्युदासः कर्तव्यः। एवं अतएव भाष्यकारैः अर्थवत् सूत्रे प्रत्ययान्त तदादि पर्युदासः कृतः। यतोहि प्रत्ययान्त तदादि पर्युदासस्य
एतादृशानि बहूनि प्रयोजनानि वर्तन्ते तदनुरोधेन भाष्यकारैः अर्थवत् सूत्रे प्रत्ययान्त तदादि पर्युदासः कृतः। प्रत्ययान्त तदादि पर्युदासा भावे हे विद्वन् बहुपटो नः पश्य भवन्तः बहुपटवः पान्तु इत्यादौ अभिष्टं तत्तत् कार्यं न सिद्ध्यति इति कृत्वा प्रत्ययान्त तदादि पर्युदासः आवश्यकः। क्रियमाणे च प्रत्ययान्त तदादि पर्युदासे इदानीं समास ग्रहणस्य नियमार्थत्वं सेत्स्यति। अथ च विधि नियम संभवे विधिरेव ज्यायान् अस्याः परिभाषायाः प्राप्तिरपि न भवति। यतो हि यदा अर्थवत् सूत्रे प्रत्ययान्त तदादि पर्युदासः क्रियते तदा राजन्ङस् पुरुषु अयं समुदायः प्रत्ययान्त तदादि भिन्नः भवति। अतः पूर्व सूत्रेणैव तस्य प्रातिपदिक संज्ञायाः प्राप्तिः वर्तते। तस्यैव राजन्ङस् पुरुषु इत्यस्य प्रातिपदिक संज्ञा विधानार्थं कृतद्धित समासाश्च इति सूत्रे कृतं समास ग्रहणं सिद्धे सति आरभमाणो विधिः नियमाय कल्प्यते इति नियमानुरोधात् नियमार्थमेव भवति। किंच इदानीं प्रधानाप्रधानयोः अप्रधानवाद कल्पना एव ज्यायसी। अस्य नियमस्यापि संचारः कर्तुं न शक्यते। यतो हि यत्र प्रधानवादे सत्येव लक्ष्यानि सिद्ध्यन्ति तत्र प्रधानस्यापि वादः अंगीक्रियते एव। एवञ्च अत्र प्रधानाप्रधानयोः प्रधानस्यैव वादकल्पना ज्यायसी इत्यस्य नियमस्यापि प्रवृत्तिः वक्तुं न शक्यते। यतो हि प्रधान अप्रधान वादकल्पनायां तु प्रत्ययान्त तदादि पर्युदासः लब्धुं न शक्यते। तथा च अत्र प्रत्ययान्त तदादि पर्युदासस्य प्रतिपादितानि प्रयोजनानि न सिद्ध्यन्ति इति कृत्वा प्रधानवाद एव कल्पनीयः लक्ष्यानुरोधात् इति कृत्वा भगवता पाणिनिना प्रत्ययान्त तदादि पर्युदास एव कृतः। पूर्व पक्षिभिः ये त्रयः हेतवः प्रदर्शिताः आसन् तेषु मध्ये द्वयोः हेतोः निरासः जातः। एकः हेतुः अवशिष्टः वर्तते यत् व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः नांगीक्रियते। तस्य निरासः श्वः वक्ष्यते। इतः परं यदि छात्राणां जिज्ञासा अस्ति चेत् वदन्तु। आचार्य, हाँ, पर्याप्ति संबंधस्य किमपि लक्षणमस्ति वा? पर्याप्ति एकः यथा संयोगः समवायः तादात्म्यम् अभेदः प्रतियोगिता अनियोगिता एते संबंधाः वर्तन्ते तद्वदेव पर्याप्तिरपि संबंधः अस्ति। पर्याप्ति इत्यस्य अधुना अयं पर्याप्ति संबंधः किमर्थम् अंगीक्रियते? तर्हि भवन्तः पठितवन्तः स्युः घटाकाशौ अयं प्रयोगः भवति। व्युत्पत्तिवादे भवद्भिः पठितः स्यात्। घटाकाशौ अयं प्रयोगः भवति किन्तु आकाशौ अयं प्रयोगः न भवति। कथम्? अधुना आकाशः एक एव वर्तते। आकाश इत्यस्य नपुंसक लिंगेपि प्रयोगः पुल्लिंगेपि प्रयोगः, अतएव आकाशौ इति उच्यते।
यद्यपि तर्क संग्रह शब्द गुणकम आकाशम इति नपुंसकलिंगे प्रयोगः कृतः वर्तते, तथापि भट्टाचार्यैः अत्राकाशौ इति पुल्लिंगे एव प्रयोगः कृतः। तर्हि आकाशौ इति प्रयोगः न भवति। कथं? शब्द गुणकम आकाशम तच्च नित्यम विभु एकम इति तर्क संग्रहे भवद्भिः पठितं वर्तते। अधुना आकाशः एकः वर्तते, अतः औ प्रत्ययोपस्थाप्य द्वित्वस्य आकाश पदार्थे बाधः अस्ति, अतः आकाशौ इति प्रयोगः न भवति। इदानीं घटाकाशौ इत्यत्र द्वित्वम् औ प्रत्ययेन उपस्थाप्यते, तच्च द्वित्वं संख्यारूपम्, संख्या गुणः भवति। गुणः गुणिनी समवाय संबंधेन तिष्ठति। तर्हि घटाकाशौ इत्यत्र द्विवचनेन उपस्थाप्यः संख्यारूपः गुणः समवाय संबंधेन प्रत्येकं घटे आकाशे च वर्तते। तर्हि आकाशेपि अधुना द्वित्वं वर्तते इति कृत्वा प्रातिपदिकार्थगत्व द्वित्व विवक्षायां द्विवचनं स्यात्, तथा च अत्राकाशौ अस्तः इति प्रयोगस्य प्रामाण्यापत्ति स्यात्। तद्दोषवारणाय द्वित्वं पर्याप्ति संबंधेन उभयत्रैव पर्याप्तं, न तु एकत्र। समुदाय वृत्ति कश्चन धर्मः येन संबंधेन समुदाये तिष्ठति स एव संबंधः पर्याप्ति संबंधः। पर्याप्ति संबंध इत्युक्ते समुदाय वृत्ति धर्मः येन संबंधेन समुदाये तिष्ठति स एव संबंधः पर्याप्ति संबंधः। तर्हि अधुना घटाकाशौ अस्तः इत्यत्र द्वित्वं समुदाय वृत्ति धर्मः, घटाकाश समुदाय वृत्ति धर्मः, सच धर्मः समुदाये समुदायेपि तिष्ठति एवं च प्रत्येकं घटे आकाशेपि तिष्ठति। तर्हि समुदाये समवाय संबंधेन स्थातुं न शक्नोति। समवायातिरिक्तेन केनचित् संबंधेन तस्य स्थितिः वक्तव्या। सच संबंधः कः? तर्हि पर्याप्ति संबंधः। पर्याप्ति संबंध एव अस्ति इत्यत्र किं मानं? तर्हि तथा प्रतीतिः भवति। उभयत्वम् इत्युक्ते द्वित्वम् उभयत्रैव पर्याप्तं न तु एकत्र इति प्रतीतिः वर्तते। तर्हि घटाकाशौ इत्यत्र द्विवचनेन उपस्थाप्यं द्वित्वम् उभयस्मिन्नेव पर्याप्तं न तु एकत्र। अतः येन संबंधेन कस्यचित् धर्मस्य समुदाये वृत्तिता बोध्यते स एव संबंधः पर्याप्ति संबंधः। अवगतम्? आमाम् अवगतम्। संख्यायाः अन्वयः केन संबंधेन भवति इति निरूपण प्रसंगे भट्टाचार्यैः पर्याप्ति संबंधस्य उल्लेखः कृतः वर्तते। अपरः कश्चन प्रश्नः? अपरः प्रश्नः नास्ति? राहुल जी? नहीं गुरुजी, ठीक है। तर्हि हाँ समापयतु। समापयामि। आदिशिवसमारम्भां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरुपरम्पराम्। अस्मद्विद्यागुरूणां चरणारविन्दयोः अद्यतनीं वाक्यपुष्पाञ्जलिं समर्प्य अत्रैव विरमामि।
स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते